त्वमग्नगिन्द्रो वृषभः सदामासि त्वम् विष्णो रुरुगाजो न मस्याः त्वम् ब्रह्मा राजिविद्ब्रह्मस्मते त्वम् विधत्तस्य च से पुलम् ध्या त्वमर्ग्रे राजापरो नो धृतम् रातस्त्वम् मित्रो भवसि तस्मलीड्याः त्वमर्यमासत्त्वर्यस्य सम्भृतवामिदधे देवभाजयः त्वमग्ने त्वष्टा विधजुरेद्यन्तमग्नाभो मित्रमहस्यमाधुरे मारृेश्व स्वन्तम् दलाम् श्रर्धो असिगुरो वसूः त्वमग्ने रुद्रो असूरो महो दिवस्त्वम् शर्धो मारुरम् रक्षयीषे रुणैरङ्गयस्त्वम् पूजापाधिरुत्मना स्वमधेद्रविनोदारम् देवस्य विनारत्रधासि त्वम् भगवान् नृपदेवस्वी त्वम् पायद्रेजस्ते स्वाग्नेतमाविश्वम्विशस्त्वाम् राजानम् सभिरत्रा व्यञ्जते त्वम् विश्वानिस्वनेकपत्यसे त्वम् सहस्राणि त्वामग्नेतर मृष्टिभिन्नहस्त्वाम् भ्रात्राय संज्ञातलोषम् त्वम् पुत्रो भवसि य सेवी धत्वम् सखा श्रेव त्वा स्याधृष्टाः त्वमग्निर्भरागेणस्यास्त्वम् वाजस्य क्ष्मतो राजयी त्वम् विधास्यनुदक्षिदावने त्वम् विसक्षूदसि यज्ञमातनी त्वमग्ने अजीजर्देपदासुषे त्वम् होत्रा भाराती वर्धते गिरा त्वमिलाः सदहि माधिलक्षासे त्वम् रत्रा वासुपते सरस्वती त्वमग्ने तुम् सुभृतवत्तमम् वयस्तव स्भागेवर्णाः सन्दृशिः श्रियाः संवाजः प्रतरणो बृहन्न सित्तम् ऋजुर्बहुलविश्वतस्पृश स्वामग्रादित्यास आस्याम् त्वाम् जिह्वाम् सुजायश्चक्रिरे कवे त्वाम्रादिषाचो अध्वरेषु षष्ठिरे त्वे देवाहविरदन् चाहूतम् स्वे अग्ने विश्वे अमृतासो अध्रुह आस देवाहविरदन् चाहूतम्